यज्ञः समेदतातु प्रजां वशून् पुष्टिं यशः यज्ञश्च मे भूयात् अग्निर्द्विहोता सभर्ता समेदतातु प्रजां पशून् पुष्टिं यशः भर्ता च मे भूयात् पृथिवी त्रिहोता सप्रतिष्ठा समेदतातु प्रजां पशून् पुष्टिं यशः प्रतिष्ठा च मे भूयात् अन्तरिक्षं चतुर्होता सविष्ठाः समेदतातु प्रजां पशून् पुष्टिं यशः विष्ठाश्च मे भूयात् वायुः पञ्चहोता सप्राणः समेदतातु प्रजां पशून् पुष्टिं यशः प्राणश्च मे भूयात् चन्द्रमा षड्धाता सवृतून् कल्पयाति समेदतातु प्रजां पशून् पुष्टिं यशः ऋतवश्च मे कल्पन्ताम् अन्नगो सप्तहाता सप्राणस्य प्राणः समेदतातु प्रजां पशून् पुष्टिं यशः प्राणस्य च मे प्राणो भूयात् द्यौ हष्टहाता सोनाधुष्यः समेदतातु प्रजां पशून् पुष्टिं यशः अनाधुष्यश्च भूयासम् आदित्यो नवहोता स तेजस्वी समेदतातु प्रजां पशून् पुष्टिं यशः तेजस्वी च भूयासम् प्रजापतिर्दशहोता स जितगो सर्वम् समेदतातु प्रजां पशून् पुष्टिं यशः सर्वं च मे भूयात् शतमानं भवति शतायुः पुरुषश्यतेन्द्रिजः आयुष्येवेन्द्रिजे प्रतिष्ठति हरिः ॐ
Oh.